श्रीगुरुभ्यो नमः अथ श्रीमन्नारायणीयम् त्रयोदशम् दशकम् हिरण्याक्षवधवर्णनम् हिरण्याक्षन्तावत् वरद चरन्तं साववर्ते पयसि निजङ्घा परिमिते भवद्भक्तो गत्वा कपटपटुधीर्णारदमुनिः पत्व। क्षणैरूचे नन्दन्तनुजमपि निन्दं स्तव बलम् समायावी विष्णुर्हरति भवदीया वसुमती प्रभो कष्टं कष्टम् किमिदमिति तेनाभिगतितः नदन् क्वासौ क्वासाविति च मुनिना दर्शितपथः भवन्तम् सम्प्रापद्धरणि धरमुद्यन्तमुदकात् अहो आरण्योऽयम् मृगयिति हसन्तम् बहुतरैः दुरुक्त्यैर्विध्यन्तम् दितिसुतमवज्ञाय भगवन्

घुष्टवियता रणालोकौत्सुक्यान्मिलति सुरसङ्घे द्रुतममुम् निरुन्ध्या सन्ध्यातः प्रथममिति धात्रा जगदिशे गदोन्मर्दे खलु भुवः गदाघादाद् भूमौ झटिति पतिताया महक मृदुस्मेरास्य मृदु स्मेरास्य महाचक्रं स्मृत्वा करभुवि दधानो रुरुचिषे दैत्ये विसृजति छिंदकरकलित्र प्रकरणा समारुष्टो मुष्ट्या सखलु समतनोत् गलन्मायामाये मायामाये किल जगन त्वयि किल, जगन्वाई किल भव विधुते ततो मायाचक्रे विदतघनरोषान्धमनसम् गरिष्ठाभिर्मुष्टिप्रकृतिभिरभिग्नन्तमसुरम् स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधीः

त्वचिच्छन्दो रोमस्वपि कुशगणश्चक्षुषिघृतम् चतुर्घोतारोङ्घ्रौ सृगपि वदने चोदर इडा ग्रहाजिह्वायान्ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यौ वरदगलदेशेऽप्युपसदः मोनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यम् सम्प्राप्तः सुखरसविकारी मधुरिपो निरुन्ध्यारोगम् मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवधवर्णनन्नाम त्रयोदशं दशकं समाप्तम् नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयं त्रयोदशं दशकं हिरण्याक्षवथ वर्णनं हिरण्याक्षन् तावद् वरदभवदन्वेषणपरं चरन्तं सावर्ते पयसि परिमिते भवद्भक्तो गत्वा कपटपडुतीर्नारदमुनिः शनैरुचे नन्दन् धनुजमपि निन्दंस्तव फलं समायाविष्णुर्हरति भवदीया वसुमती प्रभो कष्टं कष्टं किमितमिति तेनाभिगतितः न तन् क्वासौ क्वासा विदिसमुनिना दर्शितपथः धरणिधरमुद्यन्तमुदकात् अहो आरण्योऽयं मृगयिति हसन्तं बहुतरैः दुरुक्तैर्विध्यन्तन् दितिसुतमवज्ञाय भगवन् महीं दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन था प्रसफ मुत युक्ता पृथ्वी तौ पाण दैत्ये ि गृही तो नतगत नियुद्ध नी नीडन घटघडरवोषीयता रणलोकसुख्या मिलती सुरसखे दुतमुम निरुत स प्रथम मिति धात्र जगदीशे गदोन्मदे तस्मिन् तव खलु गतायां दिति भुवग छडिति पतितायां मग हो हो मृदु स्मेरास्यस्त्वं महाचक्रं स्मृत्वा करभुवि नो तुरुचिषे ततः शूलङ्कालप्रतिमरुषि दैत्ये विसृजति त्वयि चिन्तत्येन करकलितचक्रप्रकरणात् समारुष्टो मुष्ट्या स खलु विदुतं स्त्वां समतनो घलन् माये त्वाये केलजघन मोहन करी ही भवचक्र जोदेश ठनालवनिपाते नवितुते ततो मायाचक्रे विदधगनरोषाथमानसम गरिष्ठा फिर मुष्टि प्रकृति फिर विग्रन्थामसुरम स्वापातां श्रवणपदमूले निरवधीः महाकायः सोऽयं तव चरणपादप्रमथितः गलत्रक्तो वक्त्रा दभदधृषिभिश्लाखितः हि तथा त्वामुद्दाम प्रमथफर विद्योधिकृतयाः मुनीन्द्रासान्द्राभिस् स्तुतिभिरनुवन्नत्वरतनुं त्वचिच्छन्तो रोमस्वपि कुशकणश्चक्षुषिघृतं चतुर्होतारोऽङ्घ्रौ श्रुगविबतने चोधरयिटा ग्रहाजिह्वा यान्ते परपुरुषकर्णे च चा चमसाः विभो सोमो वीर्यौ भरदगलदेशेऽप्युपसतः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वतिष्ण्यं सम्प्राप्तस्सुखरसविहारी मथुरिपो निरुन्ध्यारोघं मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवथवर्णनन्नाम त्रयोदशं दशकं समाप्तं नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो अथ श्रीमन्नारायणीयम् त्रयोदशम् दशकम् हिरण्या च वथ वर्णनम् वरद भवदन्वेषण परम् चरन्तं सौवर्ते पयसि निज जङ्खा परिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारदमुनिः शनैरुचे नन्दन् तनुजमभिनिन्दं स्तव समायावि विष्णुर्हरति भवदीया वसुमतीं प्रभो कष्टं कष्टं किमितमिति तेनाभिगदितः नाभिगदितः नदन् क्वासौ वितिसमुनिना स भवन्तं सम्प्रापत् धरनिधर मुद्यन्तमुदकात् अहो आरन्ऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विध्यन्तन् विधिषुदमवज्ञाय बहवन् महीन् दृष्ट्वा दंश्च शिरसि चकितां स्वेन महसा वाधाय प्रसभमुदयुथामृथवितौ गता पानौ दैत्ये त्वमपि हि गृहीतोन्नत

जठिपतिता या महा बहो मृतस्मे रास्यस्वन सानुज कुले निर्मूलन चनम महा चक्रम स्मर्त्वा कर भूविता धानु रुरुचिशे प्रतिमर्षि दायिति विसरुजति वायिचंचिन्दये न चक्र प्रहरनात मारुष्टो मुष्ट्या सखलु विदुतं गलन् माये माया स्वल जगन् मोहनकरीः भवचक्र ज्योतिष्कनलभनि पातेन विथुते ततो माया वितत घनरो गरिष्ठा भीर मुष्टे प्रग्रदी भीर स्वपादां पुष्टीन शवाना पतमूले निरवधी ही महाकायसोयन तवचरणा पादप प्रमथिता है गलत रक्तो वक्त्रा द पत्रिशि विस्लाकीता तदा द्वामुद्दामप्रमदभरविद्योतिहृदयाः मुनीन्द्रा सान्द्राभिस्तुभिरनुवन्नत्वरतनु द्वचिच्छन्दो रोम स्वविघुषगण चक्षुषि कृतं चतुर्होतारो ख्रौ सपि वदनी चोदरयिडा ग्रहाजी क्वायांते पर पुरुष करने चचमसा हा विभोसो मुविर्यो वारता गलते से पुपसदा हा मुनींद्राइरत्या दिस्तवन मुखराइर मूतितमना हा चविलसन स्वदिन्यम् सम्प्राप्त सुख रसविहारी मथुरिपो निरुन्ध्यारोगं मे सकलमपि इति श्रीमन्नारायणीये हिरण्या च त्रयोदशं दशकं समाप्तम् नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते ीमन्नारायणीयम् त्रयोदशं दशकम् हिरण्या हिरण्याक्षवधवर्णनम् हिरण्याक्षम् तावद्वरद चरन्तं सावर्ते पयसि जङ्घा परिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारतमुनिः शनैरुचे तनुचमपि निन्दं स्तव समायावि विष्णुर्हरति भवदीया वसुमतीं प्रभो कष्टं कष्टं कि मितमिति देना न तन्वासो पासा विदि समुनिना दर्शित दर्शित पत्थर भवन्तम् संप्राप्त धारणिधर मुत्त्यन्तमुदकाद आहुआ रन्यो यम रुग्येदिहा संतम पगुतरेहि तुरुक्तायु विद्या विद्यन्तं दी दि, दीति ज्ञाय भगवन् महीन् दृष्ट्वा तं श्राशिरसि चकितां स्वेन मग सा धावा प्रसभमुदय धावाधाय पृथ्वविधौ गदापाणौ दैत्ये त्वमपि हि गृहीतो नत गतः नियुद्धेन क्रीडन् घटघटर गत ओद्गुष् वियता रणालोकौत्सुक्यान मिलति सुरसंघे तृतममुं निर्द्य संध्या त प्रथममिति धात्रा जग जगदीशे गदोनम ते तस्मिन् स्तव खलु कदायां दिदिभुवः कदा घाताद् भौमौ झटिति पतिताया महक भोः मृतुस्मेरास् मेरास्य निर्मूलनचणं मघाचक्रं स्मृत्वा करभुवि दधानो रुषिषे तदशूलङ्कालप्रतिमरुषितैत्ये विसृजति त्वयिच्छिन्दत्येन करकलितचक्रप्रकरणात् ष्ट्या स खलु विदुदं समतनो गलन्माये गलन् माये मायास्त्वल जगन्मोहनकरीः भवच्चक्रज्योतिष्कणलवनिपातेन विधुते माया मायाचक्र

तव कर तव चरण पाद प्र, प्र, प्रमथितह गलद्रक्तो वक्रा वक्रा दपत दृषि बिश्ला भिश, घित गतिहि तदा त्व, तदा तुमुद्दाम प्रमदभर विद्योतिहृदयाः मुनीन्द्रा सान्द्राभिस्तुतिभिरनुबण्ड त्वर तनुं त्वसि छन्दो रारोमस्वभिकुशगणश चक्षुषिघृतं चतुर्भोतारुङ्घ्रौ घ्रौ। सुरगपिवतने चोतरयिडा गृहा जिह्वा यान्ते परपुरुषकृगर्णे चमसाः विभो सोमो वीर्यो वरदकलदेशे देशेऽप्युपसद मुनीन्द्रैरि त्यादिस्तवनमुखरैर्मोदितमनाः महीयस्या मोत्या विमलतरकीत्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः हारी मधुरिपो निरुन्ध्या मे सकलमपि वादालयपते इति श्रीमन्नारायणीये हिरण्याक्षवथ नाम त्रयोदशं दशकं समाप्तं नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल भगवन् नमस्ते अत श्रीमन्नारायणीयं त्रयोदशं दशकं हिरण्याक्षबधवर्णनम् हिरण्याक्षन्तावद् वरद भवदन्वेषण परं चरन्तं सावत्ते पयसि निजङ्घा परिमिते भवद्भक्तो गत्वा कपटपटुधिर् नारदमुनिः शनैरुचे नन्दन्तनुजमपि निन्दं स्तव बलम् समायाविष्णोर्हरति भवदीया वसुमतीं प्रभो कष्टं कष्टं किमिदमिति तेनाभिगतितः नदन् क्वासौ क्वासाविति स मुनिना दर्शितपथः भवन्तं सम्प्राप धरणि अहो आरण्योयं मृगहिति हसन्तं बहुतरैः दुरुक्तैर्विध्यन्तन्दिति सुतमभिज्ञाय भगवन् महीन्द्रिस्वादं श्राशिरसि चकितां स्वेन महसा हयो प्रसभमुदयन्ता तदा पानो दैत्ये त्वमपि हि गृहीतो नतगदः नियुद्धेन क्रीडन्घटघटरवोद्घुष्टवियता रनालोकौत्सुक्यान्मिलति सुरसङ्घे धृतममुं निरुन्ध्या सन्ध्यातः प्रथममिति धात्रा जगदिशे गदोन्मर्दे तस्मिन् तव खलु गदायादिति भुवः गदाघाता धूमौ झटिति पतितायामह भोः मृदु स्मेरास्यस्वन्तनुजकुलनिर्मूलनचनं महाचक्रं स्मृत्वा करभुविधानोरुचिषे

भवच्चक्रज्योतिष्कनलवनिपातेन विधुते तथो मायाचक्रे वितथ घनरोषान्धमनसं गरिष्ठाभिर्मुष्टिप्रभृतिभिरभिग्नन्तमसुरं सपादाङ्गुष्ठेन श्रवणपदमूले निरवधीः महाकाय सोऽयं तव चरणपादप्रमथितः गलद्रक्तो वक्त्रादपदृष्टिभिः श्लाघितः हतिः सदा प्रमदभरविद्योतिहृदयाः मुनीन्द्रासान्द्राभिस्तुतिभिरनुवन्नध्वरतनुम् चिच्छन्दो रोमस्वपिमुशगणचक्षुषिघृतं चतुर्होतारोघ्रौ सृगपि वदने ग्रहा ग्रहाजिक्वा यान्ते परपुरुषकर्णे च चमसाः विभोरु सोमो वीर्यौ वरदकलदेशेऽप्युपसदः मुनीन्द्रैरि त्यादिस्थवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्टं सम्प्राप्त सुखरसविहारी मधुरितो निरुन्ध्यारोगं मे सकलमापि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवधवर्णनन्नाम त्रयोदशं दशकं समाप्तं नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिल गुरोमस्ते अथ श्रीमन्नारायणीयम्

शनैरुचे नंदन तनुजमपि निंदम स्तव बलम समायावी विष्णु हरति भवदीयाव वसुमती प्रभो कष्टं कष्टं किमितमिति तेनाभिगतितः नदन क्वासौ क्वासाविति समुनिना दर्शित पथः धरणि धरमुद्यन्तमुदका अहो आरण्योऽयं मृग इति हसन्तम् बहुतरैः धुरुक्तैर्विध्यन्तति सुतमवज्ञाय भगवन् महीन् दृष्ट्वा दंशा शिसी चकिता स्वे न महसा पयोधा वाधाय प्रसभ मुदयुथा पृथ्वीध गाण दैत्येमी हि गृहत तो गुद्धे न क्रीडन घट घट

मृदुस्मेरास्य स्वन्दनुजकुलनिर्मूलचनम् महाचक्रम् स्मृत्वा खरबुवि दैत्ये विसृजति त्वयि करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु वितुदं स्वाम् समतनोत् गलन् माया मायास्त्व किल जगन् मोहनकरीः भवच्चक्र ज्योतिष्कनलवनिपातेन विधुते ततो माया चक्रे। वितत घनरोषान्धमनसम्

त्वामुद्धामप्रमदभर विद्योतिहृदयाः मुनीन्द्रासान्द्राभेस्तुतिभिरनुवन्नध्वरतनुचिच्छन्दो रोमपिकुशगणश्चक्षुषिघृतम् तोर होता रोग हाओ सुगबीवा दनी चोदरे इड़ा क्रहाजिक्वायांते पर च चमसा विभो सोमो मो वीरयो वारदा गलदेशे युपसद हा उनी इंद्रेय रित्यादि महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वदिष्ण्यम् सम्प्राप्तः सुखरसविहारि मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवधवर्णनन्नाम त्रयोदशं दशकं समाप्तं नारायणाखिल गुरु भगवन्ते नारायणाखिल अथ श्रीमन्नारायणीयं त्रयोदशं दशकम् हिरण्याक्षवधवर्णनम् िरण्याक्षन्तावत् वरद भवदन्वेषणपरं चरन्तं सावर्ते पयसि निजङ्गपरिमिते भवद्भक्तो गत्वा कपटपटुधि नारदमुनिः शनैरुचे नन्दनुजमभि स्तव बलम् विष्णुर्हरति भवदीयौ वसुमती प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः नदन् क्वासौ क्वासाविधि स मुनिना दर्शितपथः भवन्तं धरणिधर मुद्यन्तमुदकात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः सुतमव न्याय भगवन् महीं दृष्ट्वा दंशाशिरसि चकितां स्वेन महसा मयो प्रसभमुदयुंथामृद विध गदापानौ दैते त्वमपि गृहीतोन्नत गदः नियुद्धेन क्रीडन घट घट रवो दुष्ट वियता रणालो मिलति सुरसंघे द्रुतममुं निंध्या सन्ध्याथमी धात्र जगदीशे गदोन्मर्दे तस्तव खलु गांति भुव गाता भूमौ झटि पतितायाम भो स्मृतस्मेरास्य स्वन्दनुजकुल महाचक्रं स्मृत्वा करभुविदधानोरुचिषे तत शूलङ्कालप्रतिमरुषि दयिते विसृजति त्वयिच्छिन्दोत्येन करकलितचक्र हरणा सृष्टो मुष्टिया स खलु विदु दम स्वाम समतनो मोहनकरी भवचक्र मास्व किल जगन्मोहनक्र ततो विदुे तथो वेतत घनरोशान्धमनसं गरिष्ठा विर्मुष्टि प्रृतिभिर भिग्नंत मसुरं स्वपादांगुष्ठेण श्रवणपद मूले निरविरवधि महा <coughs> महाकाय सोयंतव चरण पाद प्रमथि गलद्रक्तो वक्पतिदृषिश्लाघिति तदा मुद्दा प्रमदर विद्युति हृदया मुनींद्रद्र भीस्तुतिरु वनधरतनु चिछंदो रोमस्वि कुशनक्षुषिघत चतुत्तरो घ्रृगति वदनी चोदरिटा ग्रहा जिह्वायां परुषकर्णे चमसाहा विभोसोमो वीर्यं वरदगल देशे पुपसदः मुनींद्रैर्यत्यादिस्तव मुनींद्रैर्यत्यादिस्तव वन स्वनमुखरैं मोदितमनाः महियस्य मूर्त्या विमलतर कीत्या च विلسन स्वधिष्ण्यं सम्प्राप्तः विहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवधवर्णनन्नाम त्रयोदशं दशकं समाप्तम् नारायणाखिलगुरो ारायणाखिल गुरो नारायणाखिल अथ श्रीमन्नारायणीयम् त्रयोदशं दशकम् हिरण्याक्षवदवर्णनम् हिरण्या क्षन्तावत् वरद भवदन्वेषणपरम् चरन्तम् सावर्ते पयसि निज जङ्खा परिमिते भवद्भक्तो गत्वा कपटपटुधी नारदमुनिः शनैरुचे नन्दनुजमपि बलम् विष्णोर्हरति भवदीया वसुमतीं प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः नदं क्वासौ क्वासाविति समुनिना दर्शितपथः भवन्तं सम्प्रापद्धरणिधरमुत्यन्तमुदकात् अहो आरण्योऽयं मृग इति हसन्

गदा घादा धूमौ जाटीति पाती ताया महा भोहो मृदोस्मे रास्यस्कम दानुजा कोला निर्मो लैनाचनम् महा चक्रम स्मृत्त्वा कारा भूमिदा धानो रोरुचिशे ततः शोलंकाला प्रतिमा रोशी दैत्य विश्रजति समारुष्टो मुष्ट्या सखलु विदुतं स्वां समतनोत् गलन् माये मायास्त्वयि किल जगन्मोहनगरी भवच्चक्र ज्योतिष्कणलवनिपातेन विधुते ततो मायाचक्रे वितथ घनरोषान्धमनसं गरिष्ठाभिर्मुष्टि प्रकृतिभिरभिघ्नन्तमसुरम् सपादांगुष्ठेन श्रवण पदमूले निरवधि महाकाय सोयं तव चरण पात प्रमथित गलद्रक्तो वक्त्राद पद दृश्य भिश्लाघित हति तदा त्वा मुद्दाम प्रमद भर विद्योति हृदया मुनींद्रा त्वचिच्छन्दो रोमस्वपि कुशगणचक्षुषिघृतं चतुर्होतारो घ्रौ सृगपि वदने चोतरयिडा ग्रहाजिह्वायान्ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यौ वरदगलदेशेऽप्युपसदः मुनीन्द्रैरि त्यादिस्तवनमुखरैर्मोदितमना मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुखरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवधवर्णनन्नाम त्रयोदशं दशकं समाप्तं नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते अथ श्रीमन्नारायणीयं त्रयोदशं दशकं हिरण्वर्णनम् हिरण्याक्षन्तावत् वरद भवदणवेशण परम चरंतम सावर्ते पयसि निज जंगा परिमिते भवत भवत भक्तो गत्वा कपट पटु धीर नारद मुनिहि शनै शा, शनै रूचे नंदन तनुजम पिनिंदम स्तवबलम समायावी विष्णु हरति वसुमती प्रभो कष्टं कष्टं किमिदमिति तेना भिगदितः नदन क्वासौ क्वासाविति समुनिना दर्शित पथः भवन्तं संप्रापत् धरणि धरमुद्यन्तमुदकात् अहो आरण्योयं मृग इतिहासंत बहुत दुर्क्तर्ध्यी सुतम व्याय भगवन् महेन्द्रृष्वादंश्रा शिसी चकिता स्व नम सा पयोधावाधाय प्रसभमुदयुं मुदयुंथा मृद विधौ

गदोन्मर्दे तस्मिंस्तव खलु गदायान्दिति भुवः गदाघाता धूमौ झटिति पतितायामह भोः ऋतुस्मेरास्यस्त्वन्दनुजकुलनिर्मूलनचणम् महाचक्रम् स्मृत्वा करभुवि दधानोरुचिषे ततः शूलङ्काल तिमरुषिदैत्ये विसृजति त्वयिच्छिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु समतनोत् गलन्माये माये मायास्त्वयि किल जगन्मोहनकरीः विधुते ततो मायाचक्रे विततघनरोषान्धमनसम् गरिष्ठाभिर्मुष्टिप्रहृतिभिर्भिघ्नन्तमसुरम् स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधीः महाकायः तव चरणपात प्रमथि गलद्रक्तो वक्तृषिश्लाघित हति तदाद्दा प्रमद भर विद्योतिदया मुनींद्र सांद्राभिस्तुतिरुवन्नधरतनु चिठंदो रोम चतुर्होतारोङ्घ्रौ सृगपि वदने चोदरैरा ग्रहाजिह्वा यान्ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यं वल वरदगलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तव मुनीन्द्रैरि

हिरण्याक्षवधवर्णनम् नाम त्रयोदशं दशकम् समाप्तम् नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिल भगवन् नमस्ते अथ श्रीमन्नारायणीयम् त्रयोदशं दशकम् हिरण्याक्षवथ वर्णनम् हिरण्याक्षम् तावत् परदभवदन्वेषणपरम् चरन्तम् सावर्ते पयसि निज जङ्घा परिमिते भव गत्वा पपटपटुते नारदमुनिः शनै रोचे नन्दन् धनुज धनुजमपि निन्दं स्तव बलम् समायाविष्णोर्हरति भवदी याव वसुमते प्रभो कष्ट कितमी तेनागित नदन क्वासो क्वासा विशिश मुनिना दर्शित भवन्तं सम्प्रापत् धरणिधर मुत्यन्तमुदकात् अहो आरण्योऽयम् मृग इति असन्तं बहुतरैः दुरुक्तैर्विद्यन्तम् दितिसुतमवज्ञाय भगवन् महे दृष्ट्वा दंश्रा शिरसि चकितां स्वेन मह पयो धावाधाय प्रसवमुदयुङ्क्ता मृद मृदविधौ गदा पाणौ दैत्ये त्वमपि हि गृहीतोन्नतगतः नियुक्ते न क्रीडन् कटकटरवो रवोद्घुष्टियता रणालोकौ मिलति सु मिलति सुरसङ्ख्ये द्रुतममुम् निरुन्ध्या सन्ध्या तः प्रथम धात्रा जगदिशे गतो गदोन्मर्दे गदोन्मर्दे तस्मिंस्तव खलु गदायान्दिति भुवः गदाघाता भूमौ झटिति पतिताया मह भोः मृत् महाचक्रं स्मृत्वा करभुविदधानो रुरुचृरुचिषे तदक्षूलङ्कालप्रतिम प्रतिमऋषिधैत्ये विसृजति

कनलवणिपातेन विदुते त्रे पिद घन रोषाथ मनस गिर्मु प्रकृतिमसुर स्वतांगुष्ट श्रवणपत मूले निरवध महाकाय सोयन तव चरण पात प्रमतितः गलद्रक्तो वक्त्रा नपथदृषिभिः श्लाघित हती तदा त्वामुद्दामप्रमदभर विद्योतिहृदयाः मुनीन्द्रासान्त्राभिस्तुतिभिरणवह्न परतनुम् त्वचिच त्वचिच्छन्दो रोमस्वपि कुशगणश्चक्षुषि कृतं चतुरुहोतारोङ्घ्रौ सखविपतने चोतर इडा ग्रहा जिह्वा यान्ते परपुरुषकर्णे च चा समचमसाः विभोरो विभो सोमो वीर्य वरदकलदेशे मुनीन्द्रैरित्यादिस्तव तव वदन मु मुखर मुकर, मुखमुखरैर्मुदितमनः महीयस्य मूर्त्या विमलतरकीर्त्या च विलसन् स्वदिष्ण्यम् सम्प्राप्त सुकरसविकारि मधुरिपो निरुन्ध्यारोहम् मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवथ वर्णननाम त्रयोदशं दशकं समाप्तम् नारायणाखिलगुरु भगवन् नमस्ते नारायणाखिलगुरु भगवन् नमस्ते

कपटपटुधीर्नारदमुनिः शणैरूचे नन्दन् दनुजमपि निन्दम् स्तवबलम् समायावी विष्णोर्हरति भवदीया वसुमतीम् प्रभो कष्टम् कष्टम् किमिदमिति तेनाभिगदितः नदन् क्वासौ क्वासाविति दर्शितपथः भवन्तं दर्शितपथः धरणिधर सम्प्रापद्धरणिधरमुद्यन्तमुदकात् आहो आरण्योऽयम् मृगयिति हसन्तम् बहुतरैः दुरुक्तैर्विध्यन्तीति सुतमवज्ञाय भगवन् महीं दृष्ट्वा दं श्राशिरस् शिरसि चकितां स्वेन महसा पयोधावाधाय धावाधाय प्रसवमुदयुङ्क्ता मृदविधौ गदा पानौ दैते त्वमपि हि गृहीतो नत गदः नियुद्धेन क्रीडन घट गटा घट रवो घुष्टवियता रणालोक रणालो कौत्सुक्या मिलति सुर संघे जगदीशे गदोन्मर्दे तस्मिंस्तव खलु गदायाम् दिति भुवः गदा गाता धूमौ झटिति पतिताया महः भोः मृतु महाचक्रम् स्मृत्वा करभुविदधानोरुचिषे ततः श्रूलङ्कालप्रतिमरुषि दैत्ये विसृजति त्वयि चिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु विदुदम् समतनोत् समतनोद् गलन् माये मायास्त्वयि किल जगन्मोहनकरीः क्रज्योतिष्कणलनिपातेन विधुते ततो मायाचक्रे विततघनरोषान्धमनसम् गरिष्ठाभिर्मुष्टिप्रहृतिभिरभिघ्नन्तमसुरम् स्वपादाङ्गुष्ठेण श्रवणपदमूले निरवधीः

तनुचिछंदो त्वचि स्वी कुशगणशुषिधत चतुर्ोताघ्रौ सृगपि वदने चोदर इड़ा ग्रह जिह्वाया परपुरकर्णे चमसा विभो सोमो वीर मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीत्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुखरसविहारि मधुरिपो निरुन्ध्यारोगम् मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवधवर्णनन्नाम त्रयोदशम् दशकम् समाप्तम् नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयम् त्रयोदशम् दशकम् हिरण्याक्षवधवर्णनम् हिरण्याक्षन्तावद्वरदभवदन्वेषण परम् चरन्तम् सावर्ते पयसि परिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारदमुनिः शनैरूचे धनुजमपि निन्दम् स्तव बलम् समायाविष्णोर्भरति भवदीया वसुमती प्रभो कष्टं कष्टं किमिदमिति तेनाभिगतितः नदन्वासौ क्वासाविति स मुनिना दर्शितपथः भवन्तं सम्प्रापत् धरणिधरमुद्यन्तमुदकात् अहो वारण्योऽयम् मृग इति हसन्तम् बहुतरैः दुरुक्तैर्विध्यन्तम् दितिसुतमवज्ञाय भगवन् महीम् दृष्ट्वा दंष्टाशिरसि चकिताम् स्वेन महसा पयोधावाधाय प्रसव मुदयुंथा मृद विध गदापानौ दैत्ये त्वमपि हि गृहीतोन्नत गतः नियुद्धेन क्रीडन् घट मिलति सुर संघे धृतममुं प्रथममिति धात्रा जगदिषे गदोनमर्ते तस्मिं स्तवखलु गदायान द्वितीय भूवः गताघाता धूमो छटीति पतिताया महह बोहो ब्रदस्मे रास्यस्वन् दनुजकुलनिर्मूलनचनम महाचक्रं करभुविदधानोरुचिषे तत शूलङ्कालप्रतिमरुषि दैत्ये विसृजति त्वयिच्छिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु विदुदं स्वाम् समतनोत् गलन् माये मायास्त्वयि किल जगन्मोहन भव चक्र ज्योतिष कनलवणि ततो मायाचक्रे चक्रे वितत घन रोशांत मनसं गरिष्ठा बिर्मुष्टि प्रहृति भिर विघ्नंतमसुरं तव चरण पात प्रमथिता गलद्रक् वक्ता हति तदा ता मुद्दा विद्योतिदया मुनींद्रांद्रास्तुतिरनुवधरतनु त्वचिच्छन्दो रोमस्वपि कुशगणश्चक्षुषि घृतम् चतुर्होतारो सुग्रपि वदने चोदरयिडा ग्रहाजिह्वायान् ते परपुरुषि कर्णे च चमसाः विभो सोमो वीर्यौ वरदगल देशेऽप्युपसतः मुनीन्द्रैरित्यादिस्तवणमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यम् प्रम्प्राप्तः सुखरसविहारि मधुरिपो निरुन्ध्यारोगम् मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवधवर्णनम् नाम त्रयोदशं दशकम् समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयम् त्रयोदशं दशकम् हिरण्याक्षवधवर्णनम् हिरण्याक्षन्तावद्वरदभवदन्वेषणपरं चरन्तं सावर्ते पयसि निजजङ्घपरिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारदमुनिः क्षणैरूचे नन्दनुजमपि बलम् समायाविष्णोर्हरति भवदीया वसुमतीं प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः नदन् क्वासौ क्वासाविति समुनिना मुनिना दर्शितपथः भवन्तं सम्प्रापद्धरणि अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दितिसुतमवज्ञाय भगवन् महीन् दृष्ट्वा दंशा शिरसि चकितां स्वे महसा पयो धावाधायः पाणौ दैत्ये त्वमपि हि गृहीतोन्नतगद नियुद्धेन क्रीडन् घटघटरवोद्घुष्ट नियवियता रणालोकौत्सुक्यान् मिलति सुरसङ्घे धृतममुं निरुन्ध्या सन्ध्यातः प्रथममिति धात्रा गदोन्मर्दे तस्मिंस्तव खलु गदायान् दितिभुवः गदाद्घाताद् भूमौ झटिति पतितायामह भोः महाचक्रम् महा स्मृत्वा करभुवि दतः शोऽलङ्कालप्रतिमरुषि दैत्ये विसृजति त्वयिच्छिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु वितुदं स्वां सपतनोत् मायास्त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कणलवनिपातेन विधुते ततो मायाचक्रे वितथघनरोषान्धमनसम् गरिष्ठाभिर्मुष्टिप्रहृतिभिरभिघ्नन्तमसुरम् स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधीः महाकायः सोऽयं तव चरणपात प्रमथितः गलद्रक्तो वक्त्रा तपथ दृशिभिः श्लाघितहतिः तदा त्वामुद्दामप्रमदभर विद्योतिहृदयाः मुनीन्द्रासान्द्राभिस्तुतिभिरनुवर्णध्वरतनु त्वचिच्छन्दो रोमस्वपि कुशगणश्चक्षुषि घृतं चतुर्होतारोङ्घ्रौ सृगपि वदने चोदर ग्रहा विजिह्वा यान्ते परपुरुषकर्णे च च विभो सोमो वीर्यौ वरदगलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखरैर्नोर्दि मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुखरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवधवर्णनन्नाम त्रयोदशं दशकं समाप्तं नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते अथ श्रीमन्नारायणीयं त्रयोदशं दशकम् हिरण्याक्षवधवर्णनम् हिरण्याक्षन्तावद्वरत भवदन्वेषणपरं चरन्तं सावर्ते पयसि निज जङ्घापरिमिते तो कपटपटुधीर्नाद नारद दम, मुनिशन नंदन तनुजमे निंदम स्व बल्वी विष्णुर्वधीया वसुमती प्रभो कष्ट कष्ट किमीदी तेनागति नदन क्वासौ क्वासा विधि समुनिना दर्शित पथः भवन्तं संप्रबद्धरणिध जार। मुद्यन्त मुदकात् अहो आरण्यो यम मृगयिति हसन्तं बहुतरैः दुरुक्तैर्विध्यन्तन् इति, इति सुदमवज्ञाय भगवन् महीं दृष्ट्वा द्रंष्ट्रा शिरसि चकितां स्वेन महसा वाधाय प्रसव मुदयुङ्क्ता मृदविधौ गता पाणौ दैत्ये त्वमपि गृहीतोन्नतगत नियुक्ते न क्रीडन घट घट रवोदुष्टता रणालो कौत्सुक्या सुख्या मिलति सुर संघे धृतम निरुंध्या संध्या प्रथम मिति धात्रा जगदीशे गतोन्मद्ये तस्मिंस्तव खलु गतायान्दिति भुवः गताघाता धूमौ झटिति पति तायामहः भोः मृदु स्मेरास्यस्त्वं तनुजनुकुल निर्मूलनचणम् महाचक्रम् स्मृत्वा करभुवि दध तत शूलङ्कालप्रदिमऋषि दैत्ये विसृजति त्वयिच्छिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु विदुतं स्वां समतनो माया त्वयि किल जगन्मोघ नगरीः कनलवनी पातेन विदसुते तदो माया चक्रे वित वित तघन रोषांधमनसं गरिष्ठाभिरमुष्टे प्रकृति भिरभि नन्दमसुरं स्वपादांगुष्ठेण श्रवण पदमूले निरवधीहि महाकाय सोऽयन्तव चरणपादप्रमथितः गलत्रो वक्त्रा तपददृशिविश्लाघितहतिः तदा तदा त्वामुद्दामप्रमदभर विद्योतिहृतयाः मुनेन्द्रः सान्द्राभिस्तुतिभिरनुवन्न वरतनु वर... क्वचिच्छन्दो रोमस्वपि कुशगणच स्वुशगणचक्षुषिघृ घृतं चतुर्होतारोङ्घ्रौ सृगभिवदने इडा ग्रह ग्रहा परपुरुष कर्णे च चमसाः भो सोमो वीरौ वरत गल देशेप्युपसद मुनीन्द्रैयादी स्तवन मुखर मोदी मना महीीयसा मूर्तिया विमलतरकर्त्या च विलसन स्वधिक्ष्ण्यं सम्प्राप्त सुखरस विहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वादालयपते इति श्रीमन्नारायणीये हिरण्याक्षवधवर्णनन्नाम त्रयोदशम दशक समाप्त नारायणाखिलगुरो भगवन् गुरो भगवन्नमस्ते भगवन् नमस्ते गुरो भगवन्नमस्ते